ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ह्रीं बाले परमेश्वरि आवेशय आवेशय। आं ह्रीं क्रों हृदये चिरन्तिष्ठ तिष्ठ। हुं फट् स्वाहा। ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ह्रीं बाले परमेश्वरि आवेशय आवेशय। आं ह्रीं क्रों हृदये चिरन्तिष्ठ तिष्ठ। हुं फट् स्वाहा। ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ह्रीं बाले परमेश्वरि आवेशय आवेशय। आं ह्रीं क्रों हृदये चिरन्तिष्ठ तिष्ठ। हुं फट् स्वाहा। ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ह्रीं बाले परमेश्वरि आवेशय आवेशय। आं ह्रीं क्रों हृदये चिरन्तिष्ठ तिष्ठ। हुं फट् स्वाहा। ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ह्रीं बाले परमेश्वरि आवेशय आवेशय। आं ह्रीं क्रों हृदये चिरन्तिष्ठ तिष्ठ।
ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ह्रीं बाले परमेश्वरि आवेशय आवेशय आं ह्रीं क्रों हृदये चिरन्तिष्ठ तिष्ठ हुं फट् स्वाहा।